पश्यन्तु अभिज्ञानशाकुन्तलस्य लेखकः यदि कश्चन भवति चेत् सः भवति एव कालिदासः इति, एतत् स्मरणे स्थापनीयमेव। द्वितीयः अस्ति अभिज्ञानशाकुन्तलं वास्तविकरूपेण किम् अस्ति, एकमेतत् नाटकं भवति एव। अभिज्ञानशाकुन्तले अङ्कानां संख्या किमस्ति, अङ्कसंख्या भवति 7 इति। अत्र प्रमुखरूपेण अत्र रसः भवति एव, शृङ्गः रसस्य प्रयुक्तः भवति। कदाचित् प्रश्नः अपि एतत् सन्दर्भे अपि सम्भवन्ति एव, यथा प्रधान अभिज्ञानशाकुन्तले प्रयुक्तः रसः कः इति, अतः तत्र भवन्तः शृङ्गारसः इति वक्तुं शक्नुवन्ति एव। यदि सम्पूर्णं यदि कथां यदि पश्यामः तत्र वयं, तर्हि तत्र राजा दुष्यन्तः पुनश्च शकुन्तला एतयोः प्रणयः इत्युक्ते प्रेमः विषये, पुनश्च एतयोः विरहः इत्युक्ते विच्छेदः, पुनश्च अन्तिमे मेलनम् इत्यादि विषये अत्र वर्णनं भवति एव। रूपेण पश्यामः अत्र के सन्ति, अत्र नायकः भवति दुष्यन्तः, नायिका अस्ति शकुन्तला, कणुः अस्ति ऋषि, अनुसया पुनश्च प्रियंवद, एतद्वयं भवन्ति शकुन्तलया सखिद्वयं, पुनश्च अस्ति माधव्य, अत्र माण्डव्य इति भवति एव, माधव्य इति भवति, विदूषकः भवति इत्युक्ते विदूषक इत्युक्ते मित्रम् अस्ति दुष्यन्तस्य, पुनश्च गौतमी अस्ति, सङ्गरवः पुनश्च शारद्गवः इत्युक्ते कणुः आश्रमस्य शिष्यद्वयं, पुनश्च हंसपादिका वसुमती, एतौ भवतः दुष्यन्तस्य प्रथम पुनश्च द्वितीय पत्नी, अग्रे अस्ति मातली सानुमती, सर्वतमन यः भवति दुष्यन्त पुनश्च शकुन्तला यः पुत्रं भवति, मारीचि ऋषि भवति, अदिति अस्ति, दुर्वासा अस्ति, पुनश्च मेनका अस्ति। एतेषाम् अत्र एव मुख्यरूपेण किम् एते सर्वे एव मुख्यपात्राणि वर्तन्ते एव। परवर्ती समये पश्यन्तु, इतोपि अभिज्ञानशाकुन्तलं यदस्ति तद् उपजीव्यं काव्यम् अस्ति। कुतः गृहीतम् इत्युक्ते महाभारतम् अस्माकं महाकाव्यं भवति। महाभारतस्य आदिपर्वतः शकुन्तल उपाख्यानतः एव सङ्गृहीतम् अस्ति इति मतं भवति एव। तत्रापि पुनश्च एतदपि स्मरणे स्थापयन्तु, 68तः 47 पर्यन्तम् अध्यायः अस्ति, ततः एव गृहीतं भवति एव। केचन नाम विद्वांसः अपि वदन्ति पद्मपुराणस्य स्वर्गखण्डतः अपि एतत् स्वीकृतम् इति अपि बहूनामपि मतं भवति एव। पुनरेकवारम् एतत् स्मरणे स्थापयन्तु, उपजीव्यं काव्यं किम् अस्ति एतस्य उपजीव्यं काव्यमस्ति महाभारतस्य आदिपर्वणः शकुन्तल उपाख्यानम् इति, तथा एव गृहीतं भवति। सामान्यरूपेण स्मरणे स्थापयन्तु, अभिज्ञानशाकुन्तलं कुतः गृहीतम् इत्युक्ते महाभारतस्य शकुन्तल उपाख्यान, यत् शकुन्तल उपाख्यान आदिपर्वे वर्तते एव। महाभारतसम्पर्के अस्ति, यतः कदाचित् पीजीटी छात्राणां कृते आवश्यकं भवति, महाभारतसन्दर्भे प्रश्नाः भवन्ति, तत्र 18 पर्वाणि सन्ति इत्यादि विषये अग्रे चर्चां कुर्मः एव। अभिज्ञानशाकुन्तलं यदि नाटकं यदि रीतिः पश्यामः चेत् एतत् भवति वैदर्भीरीतिः एव। अत्र प्रमुखरूपेण वैदर्भीरीतिः एव प्रयुक्तं भवति एव। वैदर्भीरीतिसन्दर्भे विशिष्य कः अस्ति इत्युक्ते कालिदासः भवति। पुनश्च कालिदासस्य यदि प्रिय अलङ्कारः यदि पश्यामः चेत् तत्र प्रिय अलङ्कारः भवति उपमा अलङ्कारः। एतत् स्मरणे स्थापयन्तु, कालिदासस्य प्रिय अलङ्कारः किम् अस्ति, उपमा अलङ्कारः। अतः तत् कथनमपि प्रसिद्धमस्ति, उपमा कालिदासस्य भारवे अर्थगौरवं, भारवे कृतिः अस्ति गिरितार्जुन्यम् इति। पुनश्च दण्डीनः पदलालित्यं माघे सन्ति त्रयो गुणाः, माघस्य शिशुपालबद्धं भवति, दण्डिनः कृतित्रयं प्रसिद्धं भवति, तेषु कृतिषु एकं भवति दशकुमारचरितं, काव्यादर्शं, पुनश्च अवन्तिसुन्दरी कथा इति। तत्सर्वं स्मरणे स्थापयन्तु। उपमा कालिदासस्य इति प्रसिद्धं वाक्यं भवति, कदाचित् प्रश्नः भवितुम् अर्हति एव। अभिज्ञानशाकुन्तलस्य यदि आरम्भं वयं कुर्मः, प्रथमाङ्के किम् अस्ति, आश्रमप्रवेशः भवति। दुष्यन्तस्य आश्रमप्रवेशः भवति एव अभिज्ञानशाकुन्तलनाटकस्य प्रथमाङ्के एव। द्वितीयाङ्के किं भवति, द्वितीयं भवति आश्रमनिवेशः इति। इत्युक्ते तत्र आश्रमस्य विषये सामान्यरूपेण वर्णनं भवति, पुनश्च तद् यः विदूषकः अस्ति, विदूषकेन सह नृप एतयोः चर्चा भवति, शकुन्तलाविषये तत्र चर्चां भवति एव। अग्रे अस्ति तृतीयाङ्कः मिलन अङ्कः, चतुर्थाङ्कः इत्युक्ते शकुन्तला दुष्यन्त एतयोः मेलनं भवति तृतीयाङ्के। चतुर्थाङ्के किं भवति, शकुन्तलायाः पतिगृहगमनम् इति चतुर्थाङ्के सारांशः भवति एव। पञ्चमाङ्के किं भवति, प्रत्याख्यानाङ्कः। पञ्चमाङ्के दुष्यन्तः शकुन्तलां प्रत्याख्यानं करोति। चतुर्थाङ्के शकुन्तला दुष्यन्तस्य यद् राज्यम् अस्ति हस्तिनापुरं गन्तुम् इच्छति, पञ्चमाङ्के दुष्यन्तः शकुन्तलां प्रत्याख्यानं करोति। षष्ठाङ्कः पश्चात्तापः भवति, यदा षष्ठाङ्के राजा जानाति एव शकुन्तला तस्य पत्नी आसीत् इति, विवाहः अभवत् इति, अतः षष्ठाङ्के दुष्यन्तः पश्चात्तापं करोति। सप्तमाङ्कः पुनश्च पुनर्मेलनं भवति। अतः एवं प्रकारेण किम् अस्ति, तत् सम्पूर्णं
तत् नाटकं तथा भवति एव। एतत् सन्दर्भे प्रायः शताधिकप्रश्नाः अपि अस्माभिः निर्मिताः सन्ति। भवन्तः यदि प्राप्तुम् इच्छन्ति यद् वस्तुनिष्ठप्रश्नः, तर्हि भवन्तः ऐ बटन् मध्ये तद् लिङ्क् अस्ति, अथवा भवन्तः डिस्क्रिप्षन् मध्ये गच्छन्तु। तत्र 100 प्रश्नाः अपि सन्ति, ये प्रश्नाः अभिज्ञानशाकुन्तलतः गृहीताः सन्ति, अत्यन्त उपयोगिनः अपि प्रश्नाः भवन्ति एव। अग्रे पुनश्च पश्यामः। ज्ञातवन्तः प्रथमाङ्के आश्रमप्रवेशः, द्वितीयाङ्के आश्रमनिवेशः, तृतीयाङ्के मेलनप्रसङ्गः अस्ति, चतुर्थाङ्के तद् किं भवति पतिगृहगमनम् इति भवति, पञ्चमाङ्के प्रत्यक्षानं भवति, षष्ठाङ्के भवति पश्चात्तापः, सप्तमाङ्के पुनः मेलनमेव। यदि पश्यामः चेत् यद्यपि शृङ्गाररसस्य सम्पूर्णनाटके प्रयुक्तः अस्ति, तथापि तत्र चतुर्थाङ्कं यदि वयं पश्यामः तत्र करुणरसस्य एव अधिकाधिकप्रयुक्तः भवति एव। परवर्ती समये अस्ति चतुर्थ एव शकुन्तला स्वकीयप्रतिगृहं गच्छति। कदाचित् प्रश्नः भवितुम् अर्हति, कस्मिन् अङ्के शकुन्तला स्वकीयप्रतिगृहं गच्छति इत्युक्ते चतुर्थाङ्के गच्छति एव। नायकः को अस्ति इत्युक्ते अभिज्ञानशाकुन्तला नायकः भवति दुष्यन्तः, तस्य राज्यम् आसीत्, राजधानी आसीत् हस्तिनापुरम् इति। नायकः कीदृशनायकः आसीत् इत्युक्ते दुष्यन्तः धीरोदात्तनायकः तत्र दुष्यन्तः आसीत् एव। दुष्यन्तस्य कस्य प्रदेशस्य सः राजा आसीत् इत्युक्ते हस्तिनापुरस्य एव। एवं प्रकारेण केचन मुख्य अंशाः सन्ति एव, स्मरणे स्थापयन्तु एव। परवर्ती समये अभिज्ञानशाकुन्तलस्य नायिका का अस्ति इत्युक्ते शकुन्तला भवति, अभिज्ञानशाकुन्तलस्य नायिका भवति। कीदृशी नायिका इत्युक्ते मुग्धा नायिका भवति। शकुन्तला का अस्ति इत्युक्ते तस्य नामकरणम् इत्युक्ते शकुन्तला इति नामकरणस्य अपि कारणं तत्र भवति। कदाचित् प्रश्नः अपि भवितुम् अर्हति। तत् प्रश्नः किं भवति, शकुन्तला इति किमर्थं तस्याः नाम जातम्, अन्यं किमपि किमर्थं न अभवत्, तत्र कारणं किं भवति, शकुन्तभिः पखिभिः ललिता पालिता इति कारणात् सा शकुन्तला भवति। इत्युक्ते तस्य जन्मात् परम् एव शकुन्त पखि विहङ्गाः सन्ति, यस्य नाम भवति शकुन्तः इति। शकुन्तभिः पखिभिः लालिता पालिता इति कारणात् तस्य नाम आसीत् एव शकुन्तला इति। एतत् स्मरणे स्थापनीयमेव। अभिज्ञानशाकुन्तलस्य मङ्गलाचरणं भवति, प्रमुखं भवति। कीदृशं मङ्गलाचरणम् इत्युक्ते आशीर्वादात्मकमङ्गलाचरणं भवति। मङ्गलाचरणे छन्दः किम् अस्ति इत्युक्ते स्तग्धरछन्दः भवति, एतदपि स्मरणे स्थापनीयं। परवर्ती समये अस्ति तत्र अभिज्ञानशाकुन्तलस्य मङ्गलाचरणं किम् अस्ति इत्युक्ते या सृष्टिः सृष्टुराद्या इति तत्र मङ्गलाचरणं भवति। मङ्गलाचरणं भवन्तः अपि तद् अस्माकं यद् प्रश्नोत्तरसत्रम् अस्ति तत् भवन्तः प्राप्तुम् अर्हन्ति एव। अग्रे अस्ति कदाचित् प्रश्नः एतदपि भवति, या सृष्टिः सृष्टुराद्या, एतत् कस्य मङ्गलाचरणम् इत्युक्ते शकुन्तलस्य मङ्गलाचरणं। मङ्गलाचरणं कया छन्दसा रचितम् इत्युक्ते तद्भवति स्तग्धरा इति छन्देन एव विरचितमेव। अग्रे अस्ति अभिज्ञानशाकुन्तला नाटकस्य मङ्गलाचरणे कालिदासः कस्य स्तुतिः करोति इत्युक्ते अष्टमूर्तिशिवस्य। अष्टमूर्तिशिवानामेव तत्र स्तुतिः भवति एव। इतोपि तत्र प्रसिद्धं भवति, तत्रापि च चतुर्थाङ्को तत्र श्लोकचतुष्टयम्। एतद् वाक्यं कुतः अथवा किमर्थम् अस्ति इत्युक्ते अभिज्ञानशाकुन्तलनिमित्तम् अस्ति। तदैकं प्रसिद्धं श्लोकम् अस्ति, तद् वदामि। प्रसिद्धं श्लोकम् अस्ति, किञ्चित् न स्मरामि। अन्तिमपङ्क्तिद्वयं प्रायः स्मरणे आयाति, यथा भवति तत्र शाकुन्तलं, तत्र चतुर्थाङ्कः, तत्र श्लोकचतुष्टयं। यदि कस्यचित् स्मरणे अस्ति चेत् एतत् श्लोकमपि तद् भवन्तः अपि कामेण्ट् बाक्स् मध्ये लिखन्तु। किञ्चित् श्लोकमपि सम्प्रति न स्मरामि एव। तत्र इत्युक्ते नाटकेषु एव यदि प्रसिद्धं नाटकं यदि किं पश्यामः चेत् तद् भवति अभिज्ञानशाकुन्तलम्। अभिज्ञानशाकुन्तलनाटके अपि इतोपि तत्र उत्कृष्टं भवति, तद् भवति चतुर्थाङ्कः। इत्युक्ते यत्र शकुन्तलायाः पतिगृहगमनं भवति, तत्रापि श्लोकचतुष्टयम् इतोपि प्रसिद्धं भवति, तदेव अत्र वदति एव। अग्रे पश्यन्तु काव्येषु नाटकं रम्यम्, एतद् वाक्यं किमर्थम् अस्ति इति। अत्र काव्येषु नाटकं रम्यम् एतद् वाक्यमपि अभिज्ञानशाकुन्तलस्य उद्देश्येन उल्लिखितम् अस्ति। यदा काव्येषु नाटकं रम्यम्, एतदेव तत्र प्रथमपङ्क्तिः भवति एव। काव्यम् इत्युक्ते काव्यं द्विविधम् अत्र वदति एव, दृश्यं काव्यं, श्रव्यकाव्यं। दृश्यकाव्ये एव नाटकं प्रसिद्धं भवति, अतः भवति काव्येषु किं प्रसिद्धम् इत्युक्ते नाटकं प्रसिद्धम्। एतत् उल्लेखः किस्य कृते भवति इत्युक्ते अभिज्ञानशाकुन्तलनाटकस्य कृते एव एतद् उल्लेखः भवति एव। अग्रे वदति एव दुष्यन्तस्य
दुष्यन्तस्य विनोदप्रियः मित्रः कः एतेषु भवति इत्युक्ते अत्र किञ्चित् स्मरणे स्थापनीयं विनोदप्रियः इत्युक्ते विदूषकः इति भवति एव अत्र अभिज्ञानशाकुन्तले विदूषकः कः अस्ति अथवा दुष्यन्तस्य मित्रं कः अस्ति अत्र सम्यक् उत्तरं भवति माधव्य इति अत्र टङ्कणदोषः अस्ति एव माधव्य इति अभवत् अन्यथा माधव्य इति एव सम्यक् भवति एव स्मरणे स्थापयतु माधव्य इति भवति तदेव अभिज्ञानशाकुन्तलस्य विदूषकः कः अस्ति इत्युक्ते माधवी भवति स एव दुष्यन्तस्य मित्रं भवति एव सखा भवति एव शकुन्तलायाः सखीद्वयम् इत्युक्ते एकः भवति अनूसया अपरमेकं भवति प्रियंवदा इति प्रियं वदति इति सा प्रियंवदा कदाचित् समासमध्ये अपि पृच्छति एव प्रियंवदायाः समासः किं भवति इति प्रियं वदति या सा भवति प्रियंवदा एव शकुन्तला एतत् शकुन्तला स्वयं वदति प्रियंवदा उद्देश्येन एव शकुन्तला इत्युक्ते वास्तविकरूपेण शकुन्तलायाः पिता माता कः अस्ति इत्युक्ते सा तु शकुन्तला प्रारम्भिकसमये शकुन्तपक्षिभिः एव लालिता पालिता इति कारणात् तस्य नाम शकुन्तला जातम् इतोपि सापि कणु आश्रमे एव तिष्ठति अतः एषः तु भिन्नप्रसङ्गः अस्ति किन्तु तस्य वास्तविकमाता पिता कः भवति तत्र तस्य वास्तविकमाता भवति मेनका अप्सरा अस्ति अपर एकः भवति विश्वामित्रः एव तस्य वास्तविकपिता भवति एव शकुन्तलायाः पालितपिता कः भवति शकुन्तलायाः पालितपिता भवति महर्षि कणुः एव अग्रे अस्ति महर्षि कणुस्य शिष्यद्वयं प्रमुखशिष्योद्वयं किं भवति याभ्यां सह शकुन्तला पतिगृहं गच्छति अतः कदाचित् प्रश्न एवमपि भवितुमर्हति नाम अत्र किं भवति काभ्यां सह शकुन्तला स्वकीयपतिगृहं गच्छति तत्र भवति उत्तरं साङ्गारवः पुनश्च सारद्गवः इति एतद्द्वयोः सहित शकुन्तला किं करोति पतिगृहं गच्छति अथवा कण्वस्यापि प्रियशिष्यद्वयं भवन्ति एव परवर्ती समय अस्ति दुष्यन्तशकुन्तला विवाहः भवति कीदृशं विवाहं शकुन्तला दुष्यन्तस्य विवाहः भवति तृतीय अङ्के एतत् स्मरणे स्थापयन्तु तृतीय अङ्के एव एतयोः विवाहः भवति तद् कीदृशं विवाहम् आसीत् इत्युक्ते गान्धर्वविवाहः आसीत् एव कदाचित् एवमपि प्रश्नः भवितुं शक्नुवन्ति एव अतः ये केपि पश्यन्ति किञ्चित् अत्र स्वकीयं मतं वदन्तु कीदृशम् अस्ति इति पुनश्च स्वकीयमित्रैः साकम् एतदपि शेर् कुर्वन्तु यतोहि बहु उपकृताः सर्वे भविष्यन्ति एव शकुन्तलां श्रापं कः ददाति तदा शकुन्तलां श्रापं ददाति ऋषिदुर्वासा एव शकुन्तलां श्रापं ददाति अग्रे अस्ति शकुन्तलायाः श्रापस्य कारणं किम् अस्ति इत्युक्ते तत्र श्रापस्य कारणं भवति चतुर्थाङ्के दुर्वासैः आगमनं भवति स वारं वारं शकुन्तलाम् आहूयति किन्तु शकुन्तला तद् दुष्यन्तं स्मरति एव तृतीयङ्गे यत्किमपि भवति तत्सर्वं स्मरति यदर्थमेव अतिथिसत्कारं सम्यक् रूपेण न करोति इत्यस्मात् कारणात् एव किं भवति शकुन्तला श्रापं प्राप्नोति एव स्मरणे स्थापयन्ति कारणं किम् अस्ति श्रापं कः ददाति दुर्वासः ददाति तत्र कारणं किं सम्यक् रूपेण अतिथिसत्कारः नासीत् इति कारणात् एव अग्रे पश्यन्तु शकुन्तलां श्रापं प्राप्नवती इति शकुन्तलापि न जानाति एव तद् षष्ठ अथवा सप्तमाङ्कपर्यन्तम् अन्तिमपर्यन्तं शकुन्तलामपि न जानाति सा श्रापं प्राप्तवती आसीत् इति शकुन्तलां श्रापं प्राप्तवती इति का जानाति इत्युक्ते तस्य सखीद्वयम् एकः भवति प्रियंवदा अपरः एकः अस्ति अनूसया एव शकुन्तलां कस्मिन् अङ्के श्रापं प्राप्नोति इत्युक्ते चतुर्थ अङ्के एतत् स्मरणे स्थापयन्तु श्रापं कः ददाति इत्युक्ते दुर्वासः ददाति दुर्वासः ऋषिः अस्ति वास्तविकरूपेण दुर्वासः ऋषेः एव तद् चरित्रचित्रणम् इत्युक्ते तस्य नाटके प्रवेशः न करोति रङ्गमञ्चे तस्य प्रवेशः एव नास्ति श्रापस्य प्रभावः कस्मिन् अङ्के आगच्छति इत्युक्ते श्रापस्य प्रभावः आगच्छति एव पञ्चमे अङ्के एव पञ्चमे अङ्के एव किं भवति तत्र शकुन्तलायाः प्रत्यक्षानं भवति अतः श्रापस्य प्रभावः कस्मिन् अङ्के आगच्छति पञ्चमे अङ्के एव एतत् स्मरणे स्थापनीयं भवति एव अग्रे वदति राजा दुष्यन्तस्य पश्चात्तापविषये वर्णनं कस्मिन् अङ्के अस्ति षष्ठ अङ्के चतुर्थ अङ्के पतिगृहं गच्छति शकुन्तला पञ्चम अङ्के किं भवति राजा प्रत्यक्षानं करोति शकुन्तलायाः षष्ठ अङ्के राजा पश्चात्तापं करोति यदा धीबरतः एव किम् अङ्गुलीयकं पश्यति ततः पश्चात्तापं करोति अग्रे अस्ति राजा दुष्यन्तः पुनः शकुन्तला एतयोः मेलनं कुत्र वर्णितम् इत्युक्ते सप्तमाङ्के ऋषिमारीचेः आश्रमे एव तत्र सर्ववृत्तान्तं भवति एव ऋषिमारीचः हेमकूटपर्वते कस्य आश्रमः आसीत् इत्युक्ते ऋषिमारीचस्य एतत् किञ्चित् स्मरणे स्थापयन्तु ऋषिमारीचस्य आश्रमः कुत्र आसीत् अथवा शकुन्तला पुनश्च दुष्यन्तस्य पुनः मेलनं कुत्र भवति पुनश्च प्रश्नः विविधाः प्रश्नाः अत्र भवितुम् अर्हन्ति यथा इतोपि एकः प्रश्नः भवति यथा दुष्यन्तेन सह तस्य पुत्रस्य अथवा सर्वदमनस्य मेलनं कस्मिन् अङ्के भवति अथवा कुत्र भवति इत्युक्ते सप्तम अङ्के ऋषिमारीचस्य आश्रमे भवति एव तद्
मारीच ऋषि मारीचस्य आश्रमः कुत्र आसीत् इत्युक्ते हेमकूटपर्वते। एतत् स्मरणे स्थापयन्तु। हेमकूटपर्वत केषां कृते आसीत् इति कदाचित् प्रश्नः भवितुम् अर्हति। तत्र स्पष्टरूपेण उल्लिखितः अस्ति यत् किन्नराणां कृते इति। किन्नराणां कृते एव हेमकूटपर्वतः प्रसिद्धमासीत् एव, तेषां निवासस्य कृते। अग्रे अस्ति दुष्यन्त पुनश्च शकुन्तलया मेलनं कुत्र भवति इत्युक्ते हेमकूटपर्वतस्य मारीचाश्रमे भवति। शकुन्तलया मुद्रिकां कः प्राप्नोति, तत्र धीवरः मीनपालकः एव तत्र शकुन्तलया मुद्रिकां प्राप्नोति एव। दुष्यन्त पुनश्च शकुन्तला, यः पुत्रस्य नाम किम् अस्ति, तत्र भवति सर्वदमन, अथवा तस्य अपरनाम अस्ति भवति भरति इति। सर्वदमन इति किमर्थम् इत्युक्ते सर्वं दमयति इति सर्वदमन। कदाचित् समासमध्ये प्रश्नः भवितुं सम्भवति एव। अभिज्ञानशाकुन्तलस्य प्रारम्भः भवति नान्दीपाठः इत्युक्ते मङ्गलाचरणमपि नान्दीपाठः अपि वदन्ति एव। तत्र किमस्ति नान्दीपाठः इत्युक्ते या सृष्टिः सृष्टुराद्या इति तद् श्लोकेनैव आरम्भः भवति। एतत् श्लोकं कया छन्दसा रचितम् इत्युक्ते स्तग्धरा छन्दसा एव रचितं भवति एव। अग्रे भवति अभिज्ञानशाकुन्तलं समाप्तं केन भवति इत्युक्ते भरतवाक्येन। भरत प्रवर्ततानां प्रकृतिहिताय पार्थिवः इति भरतवाक्येनैव एतत् किं भवति समाप्तं भवति एव। आरम्भः भवति नान्दीद्वारा, समाप्तं भवति भरतवाक्यद्वारा। कालिदासस्य सर्वभूतग्रन्थः भवति अभिज्ञानशाकुन्तलम्। अत्र न सन्देहः कस्यचित् भवेत् एव। प्रमुखग्रन्थः अथवा प्रमुखकाव्यं भवति तत्र किम् अभिज्ञानशाकुन्तलम् इति। इतोपि केचन अंशाः सन्ति, शीघ्रं समाप्तं कुर्मः एव। सर्वे अंशाः अत्यन्तं महत्त्वपूर्णाः भवन्ति एव। शकुन्तला पर्वते महर्षि मारीचे आश्रमः अस्ति, तत्र एव स्वकीयमाता अग्रे अपि वदति अभिज्ञानशाकुन्तल दुष्यन्त पुनश्च शकुन्तला एतयोः मेलनविषये, पुनश्च वियोग पुनश्च पुनः मेलनविषये अत्र अधिकाधिकवर्णनं भवति। अभिज्ञान इति शब्दस्य अत्र ज्ञानं भवति, यद् ज्ञातुं यत् प्रदत्तम् अस्ति तद् अङ्गुलीयकं, तद् आधारेणैव एतद् वर्णनं भवति एव। अग्रे वदति राजा दुष्यन्तः मृगस्य पृष्ठे एव गमनं कृत्वा महर्षि कण्वस्य आश्रममेव प्राप्नोति। पुनश्च भवति यदा दुष्यन्तः कण्वस्य आश्रमं गच्छति तस्मिन् समये ऋषि कण्वः तीर्थयात्रां प्रति गच्छति। तत्र तीर्थयात्रां भवति सोमतीर्थम् इति, एतत् स्मरणे अपि स्थापनीयं भवति। तृतीय अङ्के एव उभयोः दुष्यन्त पुनः शकुन्तलयोः गन्धर्वविवाहः भवति। शकुन्तला पुनश्च कण्वः यदा वार्तालापः चतुर्थ अङ्के भवति, तस्मिन् समये एव किं भवति, कण्वः स्वयं जानाति यद् शकुन्तला गर्भवती अस्ति इत्युक्ते आकाशवाणी भवति। अनन्तरं शकुन्तलां पतिगृहं चतुर्थाङ्के प्रेषयति। तस्मिन् समये तेन सह एव के गच्छन्ति इत्युक्ते सङ्गरवः इत्युक्ते कण्वस्य प्रियशिष्यः, शारद्गवः अपर एकः शिष्यः, पुनश्च तद् आश्रमस्य प्रमुखा अथवा ज्येष्ठा यद्भवति किं तपस्विनी भवति या भवति गौतमी इति, एते सर्वे तया सहित गच्छन्ति एव। कया सहित इत्युक्ते शकुन्तलाभिः सह। परवर्ती अस्ति हस्तिनापुर यदा गच्छति तस्मिन् समये शकुन्तलयाः यद् अङ्गुलीयकं पतति इत्युक्ते कुत्र पतति इत्युक्ते शचीतीर्थे एव पतति। शचीतीर्थे स्नानसमये एव तद् शकुन्तलयाः अङ्गुलीयकं पतति एव। एतस्मिन् विषये पञ्चम अङ्के उल्लेखः भवति एव। दुष्यन्त पुनश्च दुष्यन्तशकुन्तलं किमर्थं ज्ञातुं न पारयति इत्युक्ते तद् दुर्वासया श्रापवशात् एव। इतोपि अग्रे पुनश्च वदति तद् कुत्र भवति इत्युक्ते तत्र अग्रे पुनश्च वदति, एतदपि स्मरणे स्थापनीयं भवति। शकुन्तला वास्तविकरूपेण आश्रमद्वयस्य एव तस्य निवासस्थानं भवति। एकम् आश्रमं भवति कण्वाश्रमः, प्रथमतः चतुर्थाङ्कपर्यन्तं तत्र तस्य निवासं भवति। द्वितीयम् आश्रमः भवति सप्तम अङ्के, तस्मिन् विषये उल्लेखः भवति हेमकूटपर्वते ऋषि मारीचस्य आश्रमे एव। अतः तस्य प्रथमतः चतुर्थाङ्कपर्यन्तं कण्वाश्रमः, तत्रैव कण्वाश्रमे एव उभयोः गन्धर्वविवाहः भवति। कण्वाश्रमात् एव तस्य किं भवति पतिगृहगमनं भवति, पुनः मेलनं भवति मारीचाश्रमे सप्तमाङ्के, यत् खलु हेमकूटपर्वते अस्ति एव। तत्र इतोपि अग्रे वदति बालक सर्वदमन पुनश्च शकुन्तलः मेलनं दुष्यन्तेन सह कुत्र भवति इत्युक्ते हेमकूटपर्वते स्थिते ऋषि मारीचस्य आश्रमे।
महर्षि कण्वस्य आश्रमः कुत्र आसीत् इति एकः कदाचित् प्रश्नः भवति। आश्रमः आसीत् एव मालिनी नदीतटे एव, एतत् स्मरणे अपि स्थापनीयमेव। कण्वस्य आश्रमः कुत्र आसीत् इत्युक्ते मालिनी नदीतटे एव आसीत्। यदा दुष्यन्तः गच्छति तस्मिन् समये महर्षि कण्वः कुत्र गतवान् इत्युक्ते सोमतीर्थं प्रति गतवान् शकुन्तलया सौभाग्यनिमित्तं। शकुन्तलं श्रापं कः दत्तवान् इत्युक्ते दुर्वास ऋषि दत्तवान्। मारीचि ऋषि कुत्र निवसति इत्युक्ते तत्र हेमकूटपर्वते स्थित आश्रमे एव तस्य स्थानं भवति। अग्रे अपि वदति दुष्यन्तस्य सा का पत्नी अस्ति या सङ्गीतस्य अभ्यासं कुर्वती आसीत् इत्युक्ते हंसपादिका। दुष्यन्तस्य इतोपि पूर्वमेव पत्नीद्वयम् आसीत्, एकं भवति हंसपादिका, अपरम् एकम् आसीत् वसुमती एव। अग्रे पुनश्च पश्यामः, राजा दुष्यन्तः काम् अधिकं प्रेमं कुर्वन् आसीत् इत्युक्ते सा भवत्येव वसुमती। प्रथमा पत्नी आसीत् हंसपादिका, द्वितीयपत्नी आसीत् वसुमती। एतस्मिन् विषये एव पञ्चम अङ्के उल्लेखः भवति। अङ्कस्य प्रारम्भे एव किं भवति, या हंसपादिका अस्ति सा हंसपादिका किं करोति, गीतस्य अभ्यासं करोति। गीतस्य कटाक्षेन एव नृपमेव किञ्चित् तिरस्कारं करोति, यतोहि सः विवाहात् परमेव एकवारमेव हंसपादिकाभिः सह एव स्थितवान्, अनन्तरमेव सर्वदा वसुमती सहित तिष्ठति। तदर्थमेव सः किञ्चित् कोपं करोति एव। अग्रे अपि अस्ति अभिज्ञानशाकुन्तलगुणः कीदृशः अस्ति इत्युक्ते प्रसादगुणः अस्ति। कालिदासस्य नाटकेषु कीदृशगुणः अस्ति, प्रसादगुणः अस्ति। रसस्य प्रयोगः शृङ्गाररसः। नान्दीशब्दस्य अर्थं भवति मङ्गलाचरणं। भरतवाक्यं कुत्र व्यवह्रियते इत्युक्ते अन्तिमव्यवहारं भवति। शकुन्तलया लालनं पालनं पोषणं कुत्र अभवत् इत्युक्ते कण्वाश्रमे। पुनश्च भवति यदा शकुन्तला दुष्यन्तस्य विषये चिन्तनं करोति चतुर्थाङ्के, तस्मिन् समये सा कुत्र उपविशति स्म इत्युक्ते स्वकीय यद् आश्रमस्य भवति आश्रमे उपविश्य कुर्वन् आसीत् एव। राजा दुष्यन्तस्य मनस्थितिं ज्ञातुं मेनका कां प्रेषयति, तत्र मेनका प्रेषयति सानुमतिम्। एतत् स्मरणे स्थापनीयमेव। राजा दुष्यन्तस्य मनस्थितिं ज्ञातुं तद् मेनका इत्युक्ते मेनकया भवति अप्सरा अस्ति, शकुन्तलया वास्तविकमाता अपि अस्ति। सा कां प्रेषयति, सखीं सानुमतिमेव प्रेषयति एव। अग्रे अपि अस्ति जर्मन् विद्वान् गेटे द्वारा प्रशंसितनाटकं भवति अभिज्ञानशाकुन्तलम्। इतोपि अग्रे भवति शापनिवृत्ति श्रापमुक्तिनिमित्तं दुर्वासां का प्रार्थनां करोति इत्युक्ते तत्र भवति प्रियं वद या भवति सा भवति दुर्वासामेव निवेदनं करोति शकुन्तलं श्रापमुक्तं करोतु इति। शकुन्तलयः अमङ्गलशान्तिनिमित्तं ऋषि कण्वः कुत्र गतवान् इत्युक्ते सोमतीर्थं गतवान्। पूर्वमपि उक्तवान् शकुन्तला कस्मिन् तीर्थे एव तद् स्नानसमये एव स्वकीय अङ्गुलीयकं तद् किं पतति, शकुन्तलयाः अङ्गुलीयकं पतति अथवा जलवन्दनं कुत्र करोति, शचीतीर्थे। तदपि स्मरणे स्थापनीयं। तीर्थद्वयमस्ति। कण्वः ऋषिः यत्र गच्छति तद्भवति सोमतीर्थ इति। यत्र शकुन्तला स्वकीयम् अङ्गुलीयकं एव तत् परिभ्रष्टं भवति, शकुन्तला अङ्गुलीयकं यत्र परिभ्रष्टं भवति अथवा स्वकीय अङ्गुलीयकं यत्र पतति तत् स्थानं भवति शचीतीर्थम् इति। अभिज्ञानशाकुन्तलस्य सर्वश्रेष्ठ अङ्कः भवति चतुर्थाङ्कः। पुनश्च अग्रे भवति यया सह शकुन्तला हस्तिनापुरम् आगच्छति सा महिला भवति गौतमी। तत्र त्रयः जनेशः एव शकुन्तला हस्तिनापुरम् आगच्छति। तत्र शिष्यद्वयं सङ्गरवः, पुनश्च अपरमेकम् अस्ति शारद्गवः इति। इतोपि एका तत्र ज्येष्ठा तपस्विनी आसीत् या भवति गौतमी इति। अग्रे अस्ति अग्निगर्भा समीके समान् कः भवति शकुन्तला। एतदपि स्मरणे स्थापनीयम्। अग्निगर्भा समी इति का भवति इत्युक्ते शकुन्तला भवति। दुष्यन्तशकुन्तला विवाहः पुनश्च एकवारं वदामि गान्धर्वविवाहः आसीत्। हस्तिनापुरं मध्ये किं भवति, पञ्चमाङ्के यदा दुष्यन्तः शकुन्तलां प्रत्याख्यानं करोति तस्मिन् समये एका दिव्यज्योतिः आगत्य अन्यत्र नयति। सा दिव्यज्योतिः भवति मेनका इति। एतत् स्मरणे स्थापनीयमेव। पुनश्च अग्रे अपि अस्ति किं देव पुनश्च असुर एतयोः मध्ये एव सङ्घर्षः भवति। तस्मिन् समये इन्द्रस्य सारथी आगच्छति। इन्द्रस्य सारथी भवति माताली। तद्भवति षष्ठाङ्के एतत् विषये वर्णनं भवति अन्तिमभागे। माताली आगत्य किं करोति, दुष्यन्तम् एतस्मिन् विषये वदति यद् युद्धे किञ्चित् सहायतां करोतु इति। तद्भवति सप्तमाङ्के एव। अग्रे अस्ति अग्रे किं वदति,
तद् स्वर्गतः प्रत्यागमनसमये दुष्यन्तः कुत्र गन्तुम् इच्छति इत्युक्ते मारीच ऋषेः आश्रमे एतद् भवति अपरमेकं। सर्वदमनस्य हस्ते यदासीत् रक्षकरण्डकं, तत्र औषधं किम् आसीत् इत्युक्ते अपराजितनामक औषधिः आसीत्। पुनश्च इतोपि कालिदासस्य नाटकेषु रसस्य प्रयुक्तः भवति शृङ्गाररसस्य। शाकुन्तलप्रारम्भः तथा अन्तिमं भवति एव सम्भोगशृङ्गारेण एव। अग्रे राजन् आश्रममृगयं न हन्तव्यः न हन्तव्यः, एतद् वाक्यं केन उक्तम् इत्युक्ते तपस्वी वैखानस एव वदति। यदा प्रथम अङ्के राजा मृगं हन्तुम् इच्छति तस्मिन् समये एव वैखानस आगत्य वदति एषः भवति आश्रममृग, एतद् न हन्तव्यम्, इच्छति चेत् कण्वाश्रमं गत्वा तत्र किञ्चित् विश्रान्तिं स्वीकरोतु इति। यदा भ्रमरातः एव शकुन्तला भयभीता भवति तदा एव राजा दुष्यन्तः एव शकुन्तलां रक्षां करोति। इतोपि ऋषि विश्वामित्र पुनश्च मेनकायाः कन्या भवति शकुन्तला इति राजनं कः वदति इत्युक्ते तत्र अनुशय वदति। इतोपि अग्रे स्वल्प एव विषयाः सन्ति। हस्तिनापुरस्य सन्देशं नीत्वा कण्वाश्रमं प्रति कः आगच्छति, कण्वाश्रमे दुष्यन्तस्य तं निकष कः आगच्छति इत्युक्ते एतत् करम्भक नामक एकः सेवकः आगच्छति। एतदपि किञ्चित् स्मरणे स्थापनीयमेव। द्वितीय अङ्के पुनश्च षष्ठ अङ्के एतद् माधव्यस्य एव विषयवर्णनं भवति। द्वितीय अङ्के माधव्य भवति इत्युक्ते विदूषकः भवति, पुनश्च षष्ठ अङ्के भवति, अन्येषु स्थानेषु न भवति एव। शकुन्तलां दुष्यन्तनिमित्तं शकुन्तलापक्षतः दुष्यन्तनिमित्तं प्रेमपत्रं कः लिखितुं किं तत्र उपदेशं ददाति शकुन्तलायाः कृते, सः भवति प्रियं वद इति। अग्रे इतोपि अस्ति तृतीय अङ्के भवति केन पत्रेण लिखति इत्युक्ते नलिनी पत्रेण लिखति, केन लिखति इत्युक्ते स्वकीय नखैः लिखति एव, एतदपि स्मरणे स्थापनीयम्। अग्रे इतोपि अस्ति शकुन्तलायाः अस्वस्थतायाः कारणं ज्ञात्वा सन्तिजलं नीत्वा कः आगच्छति इत्युक्ते आश्रमस्य श्रेष्ठा या भवति तपस्विनी अस्ति गौतमी, सा आगच्छति एव। सामान्यरूपेण अङ्कानां विषये पश्यामः। प्रथम अङ्कः अस्ति प्रथम अङ्के भवति भ्रमरवृत्तान्त इत्युक्ते पुनश्च शकुन्तला सखिद्वयेन सह नृपस्य वार्तालापः इत्युक्ते दुष्यन्तस्य वार्तालापः। द्वितीय अङ्के शकुन्तलायाः सौन्दर्यवर्णनम् अस्ति। तृतीय अङ्के शकुन्तला पुनश्च दुष्यन्तस्य मेलनविषयवर्णनं। चतुर्थ अङ्के शकुन्तलायाः पतिगृहगमनविषयवर्णनं। पंचम अङ्के राजा दुष्यन्तः सङ्गरव एतयोः विवादः पुनश्च प्रत्याख्यानं भवति शकुन्तलायाः। षष्ठ अङ्के दुष्यन्तस्य किं पश्चात्तापः भवति। अन्तिम अङ्के ऋषिमारीच हेमकूटपर्वते ऋषिमारीचस्य आश्रमे पुनश्च सर्वदमनस्य दर्शनं भवति, पुनश्च शकुन्तलया सह दुष्यन्तस्य मेलनं भवति। एतदेव भवति सम्पूर्ण अभिज्ञानशाकुन्तलस्य सारांशः एव। सत्रं कीदृशम् आसीत् एकवारं भवन्तः तद् अवश्यं कामेण्ट् बाक्स् मध्ये वदन्तु। यदि सत्रं सम्यक् आसीत् स्वकीयमित्रैः सह एतत् शेर् कुर्वन्तु। मिलामः अग्रिमसत्रे, तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवादः।